नमः। अन्यः वर्तते अथवा अन्या वा? पद्मावती आम् सा का? दीनदयाद्रि नैव भो दीनदयाद्रि वा? Даядрий, переименуйтесь, пожалуйста. तव समीपे नास्ति किल? तव पार्श्वभागे नास्ति? Рядом нету. Самипана. Страшно. Да. तस्याः गृहम् अन्यद्वा? Ам. आम्, Аня. अन्यद् गृहम्। श्रीगुरुभ्यो नमः, परमगुरुभ्यो नमः, पूर्वगुरुभ्यो नमः, श्रीमदानंदतीर्थ भगवत्पादाचार्य गुरुभ्यो नमः, श्री वेदव्यासाय नमः। सत् पद्मावती मया प्रेषितं तत् किं? समीचीनं। तद् अर्थज्ञानं भवति वा? नैव, कर्णाटकभाषायां भवति, कर्णाटकभाषायां भवति। अन्येषां प्रति प्रेषणीयं तत्। Yes. तत्र संस्कृतवाक्यानि बहूनि सन्ति। तत् यद्यपि पूर्णरूपेण परश्वः भवति, इदानीम् अद्य द्वादशी, अत्र त्रयोदशी, चतुर्दशी, अनन्तरं पूर्णिमा भवति। पूर्णिमा, इयं पूर्णिमा व्यासपूर्णिमा इति उच्यते, गुरुपूर्णिमा इति उच्यते। अतः गुरुपूर्णिमाम् अधिकृत्य गुरुपूर्णिमा विचारे गुरुः नाम कः इत्यस्मिन् विचारे बहु उक्तम् अस्ति तत्र। 7 दिनपर्यन्तम्, up to 7 episodes. Each episode is having 30 minutes. Okay, 7 episodes मध्ये गुरुविचारे उक्तम्। अत्यन्तं समीचीनं वर्तते, परन्तु कर्णाटकभाषायाम् अस्ति। तत् कर्णाटकभाषां न जानामि। न जानाति, परन्तु पूर्णरूपेण भगवतः श्री वेदव्यासस्य परिचयो अस्ति। गुरुः नाम कः, कथं भवति, के गुरवः भवन्ति इत्यस्मिन् विषये पूर्णरूपेण विवरणम् अस्ति। विवरणं मीन्स् एक्सप्लेनेशन्। कः गुरुः भवति, तस्य स्वरूपं किं, तत् बहवः श्लोकाः उक्ताः तत्र। अर्थात् शास्त्रे किमुक्तम् इति तत्र प्रतिपादितं। गुरुः नाम शास्त्रे किमुक्तं। लौकिकजनाः अन्यद् वदन्ति, तद्मास्तु, शास्त्रे गुरुविचारे किमुक्तं तत्सर्वं समीचीनं वर्तते। पूर्णिमा कृते व्यासपूर्णिमा गुरुपूर्णिमा भवति। तद्दिने शिष्याः गुरुं प्रति गत्वा प्रणामादिकं कुर्वन्ति, गुरुपूजां कुर्वन्ति। एवं कार्यक्रमः तत्र भवति सर्वत्रापि, गुरुपूर्णिमा इति। अस्मिन् दिने एव गतवत्सरे सः प्रधानमन्त्री अपि एकं गुरुसमीपं गतवान्, अस्माकं प्रधानमन्त्री अपि तथा आसीत्। दीनदयाद्रि परिचयः न भवति, तत्र किमपि उपरि आच्छादितवती। अतः अहं तु चिन्तितवान् हिमालयप्रदेशात् कश्चन मुनिः आगतः इति। समीचीनम्। इदानीं कुमुदाक्षः नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीय प्रवेशाय लघुसिद्धान्तकौमुदीम्। ओके, हरये नमः। इदानीं संज्ञा प्रकरणे अस्माकं
यत् नाम वर्तते त्रिविक्रमदासः समीचीनतया श्रोतव्यं भवान् अनन्तरं रष्यन् भाषायां वदतु तं संज्ञाप्रकरणम् इत्येव एतस्य नाम वर्तते अत्र किं क्रियते केवलं संज्ञा विधीयते कस्य किं संज्ञा इति संज्ञा मीन्स् नेम in this chapter it contains only the names naming ceremony is going here that's all in व्याकरण शास्त्रीय रीत्या नामकरणम अर्थात संज्ञाकरणम संज्ञा नाम नाम एव अतः प्रथमप्रकरणे मम लेखनीं गृहीत्वा किमपि लेखनं नास्ति परन्तु अथ अच् सन्धिः इति उत्तरत्र भवति तत्र सर्वत्रापि बोर्ड उपयोगं कृत्वा तत्रैव लेखनीयं भवति तथैव वक्तुं न शक्यते ज्ञातं वा अतः तत्र गत्वा बोर्ड स्वीकृत्य अहं प्रदर्शयामि भवद्भिः यद्यपि तद् रेकार्ड् भवति अनन्तरमपि दृष्ट्वा पुनः समीचीनं कर्तुं शक्यते Переведите, пожалуйста, Тривикрам Прабhu. Да, ну то есть то, что, значит, это самья пракарана, то есть это согласно грамматике, да, то есть это первый самый раздел, по сути это еще даже не грамматика, это просто описание терминов, да, то есть это термины, какой термин предписывается, какой, в общем, обозначение названий или терминов. А дальше, начиная уже с сандхи, ачарья будет писать на доске, и потому что там уже невозможно просто говорить, там нужно показывать, как сандхи работают. И тогда, в общем, уже имея запись, мы можем это все разбирать. Асту. ओके हरये नमः इदानीं ऊकालो अच् ह्रस्वदीर्घप्लुतः इत्यस्मिन् सूत्रे किमुक्तं ह्रस्वः नाम कः दीर्घः नाम कः प्लुतः नाम कः एतद् विवृतं तद्वदतु अनुवदतु Тривикрам Прабhu, переводите. Кага вадату, ачарья? भवानेव Анувадам ва? रष्यन् भाषायां वदतु Вибритим. Ахам чинтаями те не поняли, что нет? समीचीनम् अतीव Просто- सरलम् आसीत् Видимо, не все. Я पद्मावती поняла, но, может быть, не все поняли. पद्मावती Не все, надо. पद्मावती अपि वक्तुं शक्यते एवं किल Мам. एवम् इदानीम् ऊकालो अच् ह्रस्वदीर्घप्लुतः इति सूत्रे ह्रस्वः वर्णः कः दीर्घवर्णः कः प्लुतवर्णः कः इत्येव एतस्मिन् सूत्रे निरूपितम् अस्ति वदतु पद्मावती वदतु रष्यन् भाषायां В этой сутре, короче, описывается, что такое Храсва, Дирка и Плута. Какие они. समीचीनम् अनन्तरम् एवञ्च ह्रस्वो नाम कः इदानीम् उ अर्थात् एकमात्रिक अकार उच्चारणकालसदृशकालः कालकः अच् ह्रस्वसंज्ञः स्यात् इति वर्तते एकमात्रिककालकः एकमात्रकालः अर्थात् अ इत्येव एकमात्रः भवति अ इति एकमात्रः आ इति द्विमात्रः आ इति त्रिमात्रः भवति मात्र इति उच्यते एकमात्रः द्विमात्रः त्रिमात्रः ओके एकमात्रकालः अर्थात् तदेव उच्यते एकमात्रिक अकार उच्चारण काल सदृश कालकः अच् ह्रस्वसंज्ञकः
ह्रस्वः इत्यस्य अर्थः कः इत्यस्य अर्थः एकमात्रिककाले अ इति उच्चारणं क्रियते। एवञ्च ह्रस्वः नाम कः? ह्रस्वः नाम ह्रस्वः इति कस्य उच्यते? स्वरस्यैव ह्रस्वः इति संज्ञा भवति। स्वरवर्णस्य ओवल्स् अच्वर्णस्य अच् इति ज्ञातं वा? अच् नाम अ इ उ ऋ ऋ ए ओ ऐ औ एते वर्णाः अच्वर्णाः। अच्वर्णस्य अच्वर्णेषु सर्वे वर्णाः ह्रस्वसंज्ञकाः न भवन्ति। अच्वर्णेषु पुनः एकमात्रकाले यः अक्षरः उच्चार्यते अ इति उच्चार्यते तादृशकालसमानकालिकः अच्वर्णः ह्रस्वः इति उच्यते। ज्ञातं वा? सः वर्णः एव ह्रस्वः भवति, परन्तु वर्णस्य उच्चारणकालः कीदृशः भवति? एकमात्रकालिकः भवति। एवञ्च ह्रस्ववर्णः वर्णः कः? ह्रस्वः। एवञ्च ह्रस्वः नाम किं? वर्णः वर्णे ह्रस्वः इति उच्यते। एवञ्च ह्रस्व is adjective to varna. Okay, विशेषणं तत्र ह्रस्वः वर्णः, दीर्घः वर्णः, प्लुतः वर्णः। एवञ्च ह्रस्वः नाम किम्? एकमात्रकाले उच्चार्यमाणः वर्णः यः वर्तते अकारः, तादृश तत्समानकाले उच्चार्यमाणः अच्वर्णः ह्रस्वसंज्ञः स्यात् इति उच्यते। अर्थात् एकमात्रकाले उच्चार्यमाणः अच्वर्णः ह्रस्वः भवति, द्विमात्रकाले उच्चार्यमाणः वर्णः दीर्घः भवति, त्रिमात्रकाले उच्चार्यमाणः वर्णः किं भवति? प्लुतः इति उच्यते। ओके, एकमात्रकाले उच्चार्यमाणः अच्वर्णः ह्रस्वः भवति। एकमात्रकालः नाम कीदृशकालः? अयम् एकमात्रकालः। द्विमात्रकालः, त्रिमात्रकालः। एवमेव न केवलम् अकारः, अच्वर्णः इ इदानीं भवान् कः? भवतः नामधेयं किं? त्रिविक्रमदासः। दासः अत्र वर्तते। ओके, दासाः अत्र वर्तन्ते, तत्र दीर्घः। दासः अत्र वर्तते, दासाः अत्र वर्तन्ते, दीर्घः। दासाः, प्लीज कम हियर। तत्र बहुवचनं भवति, न एकवचनं, न द्विवचनं, तत्र बहुवचनं भवति। इदानीं दासाः अकारस्य एतत् पुनः पद्मावतीं प्रति यदि वदामि तर्हि अत्र पद्मावती, इदानीं वदतु पद्मावती इति शब्दं स्वीकृत्य कथं वक्तव्यम्? अत्र विशेषः वर्तते, अतः वदतु। पद्मावती शब्दं स्वीकृत्य कथं वक्तव्यम्? किं शब्दं? मया उक्तं किल, त्रिविक्रमदासः अस्ति। Ваше имя Падмавати. पद्मावती, पद्मावती विशेषः वर्तते। त्रिविक्रमदासः पश्यतु। इदानीं वदतु। पद्मावती, पद्मावती अस्ति।
पद्मावती अस्ति इति वा? अस्ति। अनन्तरं नैव पद्मावती मध्ये शृणोतु, पद्मावती मध्ये अयं क्लेशः वर्तते। कः क्लेशः? नो हियर् इस् ए लिटिल बिट डिफिकल्ट. व्हाट इज दैट मीन्स? पद्मावती शब्दः दीर्घशब्दः। ओके, यस, ह्रस्वः अस्ति। त्रिविक्रमदासः शब्दः तत्र ह्रस्वकारः भवति। कुमुदाक्षः व्रजरेणुदासः अस्ति। ओके, दासौ अथवा दासा, दासः, दासा, दासाः दीर्घं, दासाः आगच्छन्तु तत्र पृथः। परन्तु पद्मावती शब्दे अथवा दासी शब्दे किं भवति? दासी इति शब्दः एव दीर्घः वर्तते। इदानीम् अहं पद्मावती अस्ति, दीर्घः एव, अत्र ह्रस्वः न। अतः स्त्रीलिङ्गशब्दे किं वक्तव्यं? मम मतिः अस्ति। ओके, मम मतिः अस्ति। इकारान्त स्त्रीलिङ्गशब्दः। मतिः, मति, मतयः। मतिः मीन्स् नालेज्, बुद्धिः। मम मतिः अस्ति, अत्र इकारः ह्रस्वः। पद्मावती इत्यत्र दासी इत्यत्र ईकारः दीर्घः। यदि अहं पद्मावती आगच्छतु एवं चेत् प्लुतः। तत्र पद्मावती शब्दं स्वीकृत्य तत्र दीर्घः प्लुतः एव भवति। ह्रस्वः तत्र प्रदर्शयितुं न शक्यते। दासः अस्ति, दासाः दीर्घः, दासाः सन्ति, दासाः आगच्छन्तु। एवं संबोधनसमये एव प्लुत अकारः उपयुज्यते। एवञ्च अकारः, इकारः, उकारः अत्र सर्वत्र एवमेव वर्तते। ज्ञातं वा? अतः इदानीं ह्रस्वः नाम कः? एकमात्रकाले उच्चार्यमाणः अच्वर्णः ह्रस्वः भवति। द्विमात्रकाले उच्चार्यमाणः वर्णः दीर्घः भवति। त्रिमात्रकाले उच्चार्यमाणः वर्णः प्लुतः भवति। अत्यन्तं सरलरूपेण निरूपितं। ज्ञातं वा? वदतु त्रिविक्रमदासः, रष्यन् भाषायां कथं वक्तव्यं? Понятно или нет? По-моему, уже много раз повторялось столько. Ясно, да? В одном слове повторите, не помешает. Ну, то же самое, что одна матра, то есть все согласные, да, то есть ач, они, соответственно, могут быть экоматра, двиматра и триматра. То есть экоматра — это храсва, двиматра — дирга и триматра — плута. Матра — это примерно вот как доля, как удар идет. कुमुदाक्षः हरये नमः। सरलरूपेण एकमात्रकाले उच्चार्यमाणः अच्वर्णः ह्रस्वः भवति। ह्रस्वः इति संज्ञां प्राप्नोति अथवा ह्रस्वः भवति। द्विमात्रकाले उच्चार्यमाणः वर्ण अच्वर्णः एव, अच्वर्णः दीर्घः भवति। त्रिमात्रकाले उच्चार्यमाणः अच्वर्णः प्लुतः भवति। ज्ञातं वा त्रिविक्रमदास? अत्र विशेषः इदानीं पद्मावती सर्वे प्रश्नस्य उत्तरं दातव्यम्। एकमात्रकाले उच्चार्यमाणः व्यञ्जनवर्णः ह्रस्वः भवति इति मया न उच्यते। कुतः?
व्यञ्जन नाम किम्? व्यञ्जन नाम कान्सनेण्ट्स् कान्सनेण्ट्स् क ख ग ग ङ तत् व्यञ्जनवर्णाः ज्ञातं वा आम् अ आ इ उ ऊ ऋ ए ऐ ओ औ अम् अः एतत् स्वरवर्णाः स्वरव्यञ्जन called ovals अच् वर्णाः क ख ग ग ङ च च ज ज न ट ट ड ड न त त द द न प प ब ब म यरलव शश सः लक्ष तावत्पर्यन्तं व्यञ्जनवर्णाः ज्ञातं वा How? ज्ञातं ज्ञातं दट् इस् काल्ड् कान्सनेण्ट्स् व्यञ्जनवर्णे ह्रस्वः दीर्घः प्लुतः इति न उच्यते वोवल्स् मध्ये एव ह्रस्वः दीर्घः प्लुतः इति उच्यते ज्ञातं वा इदानीम् अतः मया किम् उक्तम् एकमात्रकाले उच्चार्यमाणः अचुवर्णः ह्रस्वः भवति एकमात्रकाले उच्चार्यमाणः व्यञ्जनवर्णः ह्रस्वः भवति इति न उच्यते why I am not spelling like that त्रिविक्रमदास कुमुदाक्ष रजरेणुदास गिरिराणि because रजवनिता दासी they pronounce according to the vowel, so it is depend on the vowel. because what is the Depend- main reason Because depend on the vowel or swara, so the consonants depend on become long or trimatra, or no not like that no the consonants are not in the trimatra kala because you see here I am calling you kumudaksha okay kumudaksha ityatra ksha iti tatra vyanjana varnah kila vyanjan. Yes. That's what I am calling kumudakshaha asti अत्र ह्रस्वः कुमुदाक्षाः सन्ति दीर्घः कुमुदाक्षाः आगच्छन्तु प्लुतः बट हियर पद्मावती तदुक्तं किल पद्मावती अस्ति दीर्घः वो पद्मावती परन्तु पद्मावती मध्ये क्लेशः महान् क्लेशः पद्मावती मध्ये यतः संबोधना विभक्ति मध्ये किं भवति पद्मावती मध्ये दीर्घः पद्मावती इति न वक्तव्यं संबोधना मध्ये किं भवति ईकारान्त शब्दस्य ह्रस्वः भवति कथं आह्वानं भवति पद्मावत्याः दासी वर्तते इदानीं गिरिराणी दासी वर्तते अहम दासीम आह्वयामि now I am calling this dasi how can I call a dasi oh dasi agacchatu not here I am not expressing dasi natada nasti because this is ikaranta strilinga shabdah ikaranta strilinga shabde kim bhavati संबोधना विभक्ति मध्ये ह्रस्वः भवति अतः पद्मावती शब्दः कथं पद्मावती पद्मावत्यौ पद्मावत्यः हे पद्मावती हे पद्मावत्यौ हे पद्मावत्यः ओके पद्मावती इति दीर्घः नास्ति तत्र नास्ति अतः इदानीं कुमुदाक्षः इत्यत्र क्षकारः वर्तते दासः इत्यत्र सकारः वर्तते दासः द लास्ट वर्ण इज सकार कुमुदाक्ष इत्यत्र द लास्ट लेटर इज श दैट इज कॉन्सोनेंट ओके परन्तु त्रिविक्रमदासः पश्यतु अत्र कॉन्सोनेंट नास्ति कुत्रापि नास्ति एव consonants means actually which are the consonants kha kha ga ga nga these are not consonants actually the consonant is k k
G, G, Ng. Not Ka. There are two letters. K plus A, Ka. So, in Dasa Shabda, the last letter is Akara only, not Sakara. Dasaha. Not Sakara. S plus A, Sa. Yes. So, the last one is Swaravarnaha eva. That is a vowel. And it is not a consonant. Then we will put Hraswa, Dirgha, Pluta on these vowels only, not on the consonant. So here Acharya, दासः अस्ति, अत्र दासः अ इति दासा अस्ति दीर्घः, दासाः आगच्छन्तु. वदतु पद्मावती. some Vyanjanani we can make dirgha or pluta. For example, yes. परन्तु तत्रापि तत्र इदानीं तत् मास्तु. इदानीं फारिनर्स् नेम् भवति, अमेरिकन्स् नेम्स् भवति. राबर्ट्, ओके, राबर्ट्, राबर्टा इति नास्ति, राबर्ट् इत्येव वर्तते. एवं किल? हाफ् लेटर् ओन्लि, टकारः हाफ् लेटर्, लाबर्ट्. राबर्ट् राबर्ट् आगच्छतु इत्यत्र अन्ते अकारः भवति. राबर्ट् आगच्छतु, पुनः दीर्घः कथं भवति तत्र? अत्र नास्ति. राबर्ट् राबर्ट्. इदानीं पुनः अस्माभिः किं क्रियते? अतः एतत् सर्वं कुत्र वर्तते? इदानीं संस्कृतभाषायाम् अस्ति, ज्ञातं वा? अतः वयं किं कुर्मः? Maybe your name is a Robert, then we will call him as Robertah atra vartate. We do not put Robert atti, naiva, Robertah. Kutaha? If there are two Roberts, what can I do now in Sanskrit? If there are two Roberts, how can I tell them? अतः राबर्टः, राबर्टौ, राबर्टाः इत्येव भवति. अन्यथा no, you can't say if there are Greenwich time, okay, which भवति, राबर्ट् भवति. अतः इदानीं एलेना तद् भवति अस्माकम् अन्ते स्वराक्षरः इति भवति. एलेना, रमा इतिवत्. एलेना, Elene, Elena. If you cut that word in the last letter, if you cut it, then we will put akara there also, or ikara, or ukara. Otherwise, we can't express the shabdas. Okay? Ataha idanim dasaha. Dasaha samichinam. Dasaha, dasau, dasaha. अत्र इदानीम् अहं वदामि, अत्र दासाः सन्ति. समीचीनं वा? कुतः? कुमुदाक्षः एकः दासः, व्रजरेणुः दासः, त्रिविक्रमः दासः. एवञ्च अत्र कुमुदाक्ष, व्रजरेणु, त्रिविक्रम दासाः सन्ति. दासः वर्तते कुमुदाक्षः, दासौ कुमुदाक्ष प्लस व्रजरेणुदास, दासौ वर्तते, वर्तेते, दासाः वर्तन्ते. अथवा विद्य अस्ति, स्तः सन्ति. कुमुदाक्ष दासः अस्ति, कुमुदाक्ष व्रजरेणुदासौ स्तः, कुमुदाक्ष व्रजरेणु त्रिविक्रम दासाः सन्ति. अस्ति, स्तः, सन्ति. ओके, पद्मावती अन्यत् नाम वदतु. स्त्री नाम
the ending with a consonant only. Atra Russia मध्ये Mala. Mala. माला तत् समीचीनं भवति नैव Ким? half Ким шаб? consonant half На согласный, который На заканчивается. согласную? Тамар, Тамар. डमार वा किं Санскрит нама? संस्कृत नाम मास्तु Mas. रशियन नाम Alexander. In Russian language, Russian feminine language gender and on Yelena मास्तु vowels. Yelena अनन्तरं सर्वे आसन् Yelena इति भवति तत्र दीर्घः भवति Yelena सर्वदा दीर्घः एव तथा नास्ति हाफ व्यञ्जन रूसी भाषायां स्त्रीणां नामानि प्रायः अच् भवति अच् भवति वा अच् भवति आना येलेना तमारा आ इ उ तत्र केवलं तत् समीचीनं भवति एवं चेत् तत्र कष्टं नास्ति नैव इदानीम् अमेरिका मध्ये राबर्ट् भवति किल राबर्ट् I have a question. Can I ask a question? Yes, why not? Yeah, about the Dirga and Pluta vowels. Which kind of vowels except E doesn't have this Dirga and Pluta matra? Everywhere. लेकिन परंतु दीर्घः एव भवति दीर्घः स्वरवर्णेषु दीर्घः भवति प्लुतः भवति क्वचित् स्वरवर्णेषु दीर्घः नास्ति तदेव उक्तम् इदानीं ये इति भवति ऐवन् ऋल् ए ओङ् ए ओ इत्यत्र ह्रस्वाक्षरः नास्ति ओन्ली दीर्घाक्षर and प्लुताक्षर is there ह्रस्वाक्षरः तत्र न भवति तदेव उत्तरत्र उच्यते तत् भवद्भिः कण्ठस्थीकृतम् इदानीं किम् अत्र लिखितम् अस्ति इदानीं लृवर्णस्य 12 तस्य दीर्घ अभावात् इति लिखितं लृ इति वर्णः वर्तते लृवर्णस्य प्लुताक्षरः वर्तते दीर्घः नास्ति लृ इति भवति येषामपि 12 तेषां ह्रस्वाभावात् ए ओ ऐ औ एतेषां वर्णानां ह्रस्वाक्षरः नास्ति केवलं दीर्घाक्षरः एवं प्लुताक्षरः एव वर्तते ज्ञातं वा तदानीं तथा इकारस्य इदानीं पद्मावतीं प्रति उक्तवान् अथवा दासीं प्रति अहम् उक्तवान् दासी शब्दे इदानीं मया उक्तं दासी इति दीर्घः एव भवति परन्तु दासी शब्दे अन्ते ईकारः वर्तते अतः दीर्घः इति उक्तं परन्तु इकारस्य ह्रस्वः नास्ति इति न वदामि इकारस्य ह्रस्वः वर्तते दासी शब्दे पुनः दासी इति दीर्घः एव वर्तते पद्मावती इति दीर्घः एव भवति इकारः ह्रस्वः कुत्र भवति मया उक्तं मतिः बुद्धिः कृतिः श्रुतिः अत्र सर्वत्रापि इकारस्य ह्रस्वः वर्तते पद्मावती दासी गौरी नदी इत्यादिषु शब्देषु दीर्घः रमा दीर्घः एव ओके तत्र दीर्घः भवति ह्रस्वः भवति तत्र अकार इकार उकार एतेषां वर्णानाम् 18 भेदाः ह्रस्वः वर्तते दीर्घः वर्तते प्लुतः वर्तते परन्तु इदानीम् अहं वदामि इदानीं मतिः ज्ञातं वा मतिः अथवा कृतिः
कृति इत्यत्र इकारः ह्रस्वः. Okay, this type the question you have to ask me. पद्मावती अत्र दीर्घः वर्तते. ज्ञातं वा पद्मावती? ईकारस्य प्लुतं प्रदर्शयतु. प्लुतं नास्ति. प्लुतं नैव. प्लुतः कुत्र वर्तते? लिखित्वा प्रदर्शयतु इदानीं. भवति वा? आकारस्य इदानीं दासः. ओके, दासाः. ओके, you can write dasaha and as well as dasaha, but now I am asking, how can you write the pluta? गिरिराणी दासी तदेव पृच्छति इदानीं. प्लुताक्षरस्य लेखनं कथं? दासाः. No, in the sound I can say dasaha. Чихнамасти. Acharya, чихнамасти. Чихнамасти एव तत् प्रदर्शनाय. प्रदर्शनाय स्वरे भवति. परन्तु लेखनरूपेण चिह्नमस्ति एकम्. नैव, तत्र चिह्नं नाम तदेव उच्यते. अतः उत्तरत्र सूत्रे किमुच्यते? स्वरितसंज्ञः उच्यते. उदात्त अनुदात्त स्वरित इति भवति तत्र. अतः उपरि किञ्चित् चिह्नं देयं भवतु. तत्र आगच्छतु इति यदि प्लुतस्वरः भवति तर्हि कदाचित् तस्य स्वरितसंज्ञा भवति. उच्चैरुदात्तः नीचैरनुदात्तः समाहारस्वरितः इति वर्तते. दीर्घस्य स्वरितसंज्ञा भवति. तदेव इदानीम् उच्यते. एवम् एतत् ह्रस्वदीर्घप्लुतानां विषये अभूत् इदानीम्. अनन्तरम् उदात्तः अनुदात्तः स्वरितः इति संज्ञा वर्तते. इदं पुनः इयं या संज्ञा वर्तते तदपि लिखित्वा न वयं प्रदर्शयामः. परन्तु किं क्रियते? we decided that if that letter is in udatta, then we will put a one on that letter. One. Okay. If a vowel is become anudatta, then we will put a underline for that letter also. One line. परन्तु तत्र लेखनं नास्ति. उदात्तः अनुदात्तः स्वरितः इति उच्चारणे संज्ञाः भवन्ति. इदानीम् अस्माभिः उच्यते अग्निमीले पुरोहितम् इति वर्तते. अग्निमीले मी इति यदि उच्यते तर्हि स्वरितसंज्ञा भवति. पुरोहितम्. एवम् उच्चारणकाले उदात्तस्वरः अनुदात्तस्वरः स्वरितसंज्ञानां ज्ञानम् वेदानाम् उच्चारणकाले एव भवति. लौकिकवाक्ये उदात्तस्वरं वा अनुदात्तस्वरं वा स्वरितस्वरं वा न वयं प्रयुञ्ज्महे. ओके. इदानीं वाक्यस्य सम्भाषणकाले तन्न भवति. वेदानां पठनकाले एव इदानीं गायन्ति त्वा गायन् इति उच्यते. स्वरितसंज्ञा भवति तत्र. गायन्ति त्वा गायत्रिणः गायत्रिणः इत्येव वर्तते. परन्तु कथनकाले किं भवति? गायत्रिणः इति नीचैः अनुदात्तः. नीचः क्रियते, स्वरः नीचः भवति, तदानीं तस्य वर्णस्य अनुदात्त इति संज्ञा. उच्चः भवति उदात्तसंज्ञा. उच्चैरुदात्तः नीचैरनुदात्तः
स्वरः एव अग्निमीले इति उच्यते। मी इति स्वरे तथा उच्चस्वरः भवति तदानीम् उदात्तसंज्ञा। नीचसंज्ञा नीचस्वरेण यदि उच्यते तर्हि अनुदात्तसंज्ञा। इति द्विवारं कथनं भवति तत्र स्वरितसंज्ञा भवति। तदेव गायत्री मन्त्रेपि तदेव उच्यते। गायत्री ॐ तत्स इति वर्तते। यद्यपि तत् सः इति वर्तते परन्तु अस्माकं कथनं कथं भवति तत्सा तत्स इति वर्तते तत्सा इति उच्यते। सकारस्य उपरि क्रियते तत्र उदात्तस्वरः वर्तते। तत्सा वितुर्वरेण्यं वितुर् अनुदात्तस्वरः वरेण्यं स्वरितसंज्ञा भवति। एतत् अनन्तरं ज्ञायते एतत् अतीव इम्पार्टेण्ट् न भवति। व्याकरणस्य अध्ययनकाले एतत् इम्पार्टेण्ट् न भवति यतः वेदोच्चारणकाले भवति। अपि च एतत् व्याकरणशास्त्रे कुतो वा उच्यते व्याकरणशास्त्रसम्बद्धम् एतदपि परन्तु आत्मनेपदी परस्मैपदी इति धातुमध्ये विभागः भवति। परस्मैपदी धातुनः आत्मनेपदिनः परस्मैपदिनः इति भवति। आत्मनेपदं कुत्र भवति इत्यस्मिन् विचारे अनुदात्तङ्नित आत्मनेपदम् इति सूत्रं वर्तते। अनुदात्तस्वरेण यत्र भवति तर्हि आत्मनेपदम् इत्युच्यते। तत् कथं ज्ञायते अस्माकम् अनुदात्तस्वरेण वर्तते अनुदात्तस्वरेण वर्तते एतत् सर्वं न ज्ञायते। अतः किमुच्यते उपदेशे तथा वर्तते इति लिख्यते तावदेव। इदानीं श्रोतुं न शक्यते तत्सर्वं लिख्यते। अनुदात्तस्वरेण अत्र अनुदात्तस्वरः वर्तते एवञ्च तर्हि आत्मनेपदत्वं भवति तथा ज्ञायते। उत्तरत्र अहं वदामि। इदानीं धातुपाठ्ये आचार्य धातुपाठ्ये तत्र स्वराः स्वराः धातुपाठ्ये पाणिनीय धातुपाठ्ये स्वराः तत्र सन्ति भवति तत्र तदेव उच्यते। तत्र Переведите, пожалуйста, Тривикрама Прабху немножечко. स्वरितङ्नित आत्मनेपदम् इति वर्तते। स्वरितङ्नित आत्मनेपदम् इति स्वरितस्वरः यदि भवति तर्हि नकार इत् भवेत् स्वरितस्वरः तत्र भवति चेत् आत्मनेपदं भवति इति उच्यते। परन्तु तत्तु धातुमध्ये किं स्वरितस्वरः वर्तते उदात्तस्वरः अनुदात्तस्वरः यः कोऽपि अस्माकं पुरतः आगत्य न वदति किल। इदानीं सर्वं ग्रन्थमध्ये लिखितं किल। लेखनसन्दर्भे कथं ज्ञायते न ज्ञायते परन्तु तत्र लिख्यते। किं लिख्यते स्वरितस्वरे वर्तते अनुदात्तस्वरे वर्तते इति प्राचीनकालात् आरभ्य एवं लिखितम् अस्ति। तद्दृष्ट्वा ओहो एवं चेत् अत्र स्वरितस्वरः वर्तते अतः अस्य आत्मनेपदम् इति भवति। ओके किञ्चित् वदामि संक्षेपेणार्थं। То есть еще раз, вот эти все удатта, анудатта, сварита, это все относится к ведическому санскриту, то есть только там есть это повышение тонов, повышение, понижение и равный тон. Вот, то есть это все относится к ведическому санскриту, по сути для нас это не так важно. Вот, и вот эти вещи, они также могут быть в Дхатупадхи, то есть в списке корней. Вот, там это может быть тоже обозначаться ну, в таком изначальном классическом. Вот, но в целом сейчас это тоже не надо, потому что сейчас это все уже подписывается. То есть это для обозначения корень атманипада или парасмайпада. Вот, то есть сейчас это все уже не имеет такого большого значения. Это просто вот чисто, чтобы мы какое-то имели представление об этом. Масту. हरे नमः। इदानीम् अत्र कुतः उक्तम् इदानीम् एवं चेत् उच्चैरुदात्तः नीचैरनुदात्तः समाहारस्वरितः इत्येतत् अत्र कुतः उक्तम्? अत्र कुतः उक्तं नाम अ इत्यस्य
अष्टादश भेदाः सन्ति। अ अकारः कति भेदः अकारः अयम् अकारः 18 divisions are there in akara. अकारः अ आ इति स्वरितस्वरेण अनन्तरं पुनः अ इति उदात्ते अनुदात्ते स्वरिते एवञ्च एवं स्वरत्रयेण पुनः अकारस्य त्रैविध्यं पुनः उदात्तानुदा ह्रस्वदीर्घप्लुतत्वेन त्रैविध्यं ओके टोटली 9 divisions अभूत् अनन्तरं आ आ आ इति यद्युच्यते मुखसहितया उच्यते चेत् अनुनासिक अकारः भवति अ न अत्र नासिका न उपयुक्ता अतः अननुनासिकः अकारः भवति एवञ्च 9 अकारास् आल्सो अनुनासिक and अननुनासिक भेदेन 18 divisions भवति 18 भेदाः भवन्ति इति कथनार्थम् अत्र उदात्त अनुदात्त स्वरित संज्ञानां सूत्राणि अत्र लिखितानि ज्ञातं वा उच्चैरुदात्तः अतः एतत् सर्वं कण्ठस्थीकरणीयम् अत्र विशेषरूपेण उपयोगः न भवति एतेषां पुनः इको एनचि इति उत्तरत्र भवति अच्सन्धिः तस्मात् सर्वं ज्ञातव्यं भवति एतत् केवलं कण्ठस्थीकरणम् इदानीम् ओके अनन्तरं बहुकालानन्तरम् अस्य उपयोगः ज्ञायते एव मुखनासिकावचनो अनुनासिकः इत्यस्य अर्थः कः मुखसहित नासिकया उच्चार्यमाणः वर्णः तदेव उक्तं मुखं नाम संस्कृतभाषायां पश्यतु मुखं नाम किं वाट् इस् द मीनिङ्ग् आफ् मुख पद्मावती अन्यत्र पश्यति पद्मावती वाट् इस् द मीनिङ्ग् आफ् मुख because I am telling mukha means actually two meanings. This is fully called as mukha. Okay, Chandramukhi Chandravat mukham yasya sa Chandramukhi. Okay, Padmavati Chandramukhi bhavati tatra mukham nama kim mukham nama the whole mukha not only the mouth okay ataha chandra iva mukham yasya sa athva idanim atra mukham nama kim mukham nama kevalam mouth vadanam naiva purna vadanam mouth only okay taduchyate mukha sahita nasikaya mukham nama atra kevalam mouth mukha sahita nasikaya. And whenever if we want to spell a letter, and that time, if we use nasika and as well as mukha, that means mouth, then that letter is called as anunasika. Okay, mukha sahita nasikaya उच्चार्यमाणः वर्णः अनुनासिक संज्ञस्यात्. If we do not take the help of nasika, then that letter is ananunasika. It is not called as anunasika. If we take the help of nasika, nose, then only that letter is called as anunasika. Okay? Idanim vadatu. Trivikramadasaha. Kimiti? Переводите. Бхавати vadatu. Ну, понятно, что вроде так. Понятно, Надо что если немножко... муха и если рот и нос, значит ананасика, а если нет носа, значит समीचीनं समीचीनं तदेव उक्तम् एवञ्च अ इ उ रु येषां वर्णानां प्रत्येकम् 18 भेदाः ओके अकारस्य 18 इकार उकार ऋकार
एवञ्च चतुर्णां वर्णानां केवलम् 18 भेदाः सन्ति। लृवर्णस्य 12, लृ इत्यस्य पुनः ओन्ली 12 डिविजन्स्। कुतः दीर्घः भवति, तत्र दीर्घः न भवति। येषामपि 12 ए ओ ऐ औ एतेषां कृते ह्रस्ववर्णः नास्ति, परन्तु अस्माकं कर्णाटकभाषायां वर्तते। परन्तु ये इति वर्तते, परन्तु संस्कृतभाषायां नास्ति। रष्यन् भाषायां वर्तते वा? वर्तते। टु ए परन्तु इदानीं यत्त यन्दु कर्णाटकभाषायां येनु what means येनु, there that will become dirgha. In संस्कृत भाषायां पुनः तथा नास्ति। ये इति एकमेव, तत् दीर्घाक्षरः एव, तत्र दीर्घाक्षरमेव, तत्र ह्रस्ववर्णः नास्ति। ए ओ ऐ औ चतुर्णां वर्णानां ह्रस्वः नास्ति। अनन्तरं तुल्यास्य प्रवत्नं सवर्णम् इति उच्यते। तत् इदानीं तद् ज्ञातव्यं भवति। इदानीं सावर्ण्यसंज्ञा उच्यते। किम् उच्यते? सावर्ण्यसंज्ञा उच्यते। वदति सावर्ण्यसंज्ञा नाम किं? सिमिलियर letters. We will in letters मध्ये similarity उच्यते। सवर्णाः इति उच्यन्ते। तत् कुतः उच्यते? उत्तरत्र रूपाणां सिद्धौ इदम् उपयुक्तं भवति, अतः सवर्णसंज्ञा इति उच्यते। सवर्णसंज्ञा नाम किं? Similarity in the letters. How can the letters will take similarity? अकुह विसर्जनीयानां कण्ठः तदेव उच्यते। इदानीं there are two things. One is that is the place where the air touches in our mouth, that is called as sthana, and spelling the letters we will put effort. Okay, in that effort also it varies. If I want to spell a letter, I will put little effort. Where? Ka. I will put a little effort, ka. But if I want to say the second letter, kha, ga, gha. If I want to spell gha, I will put more effort. That effort is called here prayatna. Okay, one is sthana and another one is prayatna. In prayatna also there are two types. Effort means prayatna. In prayatna also two types. One is abhyantara prayatna and another one is bahya prayatna. Okay, one is abhyantara prayatna, anantaram bahya prayatna. Bahya prayatna idanim mastu. आभ्यंतर प्रयत्नः एवं ताल्वादि स्थानं ययोः वर्णयोः अथवा येषां वर्णानाम् आभ्यंतर प्रयत्नः तथा स्थानञ्च समानं भवति, तर्हि तेषु वर्णेषु मध्ये सवर्णसंज्ञा भवति। त्रिविक्रमदासः गॉट इट? आम्। किं वदतु? येषां वर्णानां मध्ये उच्चारणकाले स्थानसाम्यं भवति, अनन्तरं
प्रयत्नश्च समानः भवति। येषां वर्णानाम् उच्चारणे प्रयत्नः समानः भवति। उच्चारणकाले अस्माभिः मुखमध्ये अर्थात मौत् मध्ये प्रयत्नः स्थानञ्च यदि समानं भवति तर्हि तेषु वर्णेषु मध्ये सवर्णसंज्ञा भवति। अतः किं क्रियते इदानीम् अकुह विसर्जनीयानां कण्ठः इति उक्तं। स्थानं कुत्र एवं चेत् प्रयत्नः कः इत्येतत् ज्ञातव्यं भवति। वर्णानां कृते स्थानं कुत्र भवति, उत्पत्तिस्थानं किम्, एवं प्रयत्नः उत्पत्ति उच्यते अकुह विसर्जनीयानां कण्ठः। कण्ठस्थाने अ क ख ग घ ङ ह विसर्गः इत्येषां वर्णानाम् उत्पत्तिस्थानं किं भवति, कण्ठः। अतः अकुह विसर्जनीयानां कण्ठः। अनन्तरं मुखे एव नाम इन् दिस् मौत् ओन्ली तालुस्थानम् इति उपरि वर्तते। तालुस्थाने केषां वर्णानाम् उत्पत्तिः, इचु यशानां तालु इ च छ ज ज न एतेषां वर्णानाम् उत्पत्तिः तालुस्थाने भवति। ओके, इचु यशानां तालु। एवं ऋटुरषाणां मूर्ध ऋ ट ठ ड ड ण एतेषां वर्णानाम् उत्पत्तिस्थानं मूर्धा इति भवति। अन्तः एव inside of mouth only. ऋटुरषाणां मूर्धा लृतलसानां दन्ताः. If there is no teeth, that person cannot spell perfectly these letters. Lr, tu, tu, ta, ta, da, da, na. If there is no teeth, no, he can't spell these letters. Ta, ta, because here this tongue touches to the teeth. If there is no teeth, then how can he spell it? Ta, ta, da, da, na. Okay? ऋतुलसानां दन्ता सा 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 इति कथनेपि इयं जिह्वा किं भवति? जिह्वा it touches to the teeth. सा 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 अत्र। अतः इति येषानां ऋतुलसानां दन्ताः उपूपद्मानीयानाम् ओष्ठौ उ उ उ केषाञ्चित् पुरुषाणां किं भवति? ओष्ठः न भवति। ओष्ठः नाम किं त्रिविक्रमदासः? लिप्स्। ओष्ठः ओष्ठः यदि न भवति अथवा ओष्ठौ यदि न भवति तर्हि उ उ इति उच्चारणं कर्तुं न शक्यते। एवं प प ब ब म। You see, if you want to spell that one, you have to use the lips. Pa, pa, ba, ba, ma. Brother Rendasaha, vadatu, papa, baba, ma. Papa, baba, ma. Please have this one. Va, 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 va. Acharya, pu iti pa vargah. Yes, correct. Pu iti ka vargah. एवं उकारः यदि तद् उत्तरसूत्रे एव उच्यते। कुचुटु तुपु इति उदितः इति वर्तते। कु टु टु पु
एते उदितः उकारः अत्र इत् भवति अतः पु इति उक्ते प प ब भ म कु इत्युक्ते क क ग ग ङ चु इत्युक्ते च छ ज ज न ओके अतः अकुह विसर्जनीयानां कण्ठः अ कु इति उक्तं कु मीन्स् क क ग ग ङ उकारः कुत्र गतः नैव उकारः इत् भवति इत् भवति चेत् कुतो वा गच्छति यदि इत् भवति तर्हि तस्य लोपः इति सूत्रं वर्तते इदं सूत्रं किं वदति यः इत् भवति तस्य लोपः भवति इति उक्तं तस्य इतो लोपः इति उक्तम् अतः कु इत्यत्र उकारः इत् संज्ञकः भवति अतः तस्य लोपः इति सूत्रेण तस्य लोपः भवति क ख ग ग ङ एतदेव स्वीक्रियते okay in vyakarana you see here in vyakarana or tarka shastra vyakarana shastra or in vedanta shastra it is so particular there is no a single dirgha or harsva is waste we can't find this is waste this is not waste no one cannot find a harsva or dirgha will become waste here every letter harsva and dirgha has its own prayojana okay अतः अत्र कुच न यथा आङ्ग्लभाषायां वदामि न यथा आङ्ग्लभाषायां भवितुं शक्नोति कदाचित् भाषायां बहु भवति अत्र किमपि न भवति एकमपि अक्षरम् एकस्वरः एकः दीर्घः अपि अत्र कदापि व्यर्थतां न गच्छति इदानीं पश्यतु धर्मक्षेत्रे कुरुक्षेत्रे ओके समवेताः युयुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत संजय okay here why they are put here mamakaha pandavaha chaiva cha plus eva why this cha what is the meaning of cha and eva why they used cha and eva here only chandas purnartham kim kritam asti va shloka rachanartham cha अपि एव इत्यादिकानां वर्णानां उपयोगः न क्रियते तस्य कश्चन अर्थः भवत्येव अन्यथा चकारस्य अपि इत्यस्य एवम् इत्यस्य न भवति यदि पद्मावती श्लोकं करोति तर्हि चकारस्य अपि सदा यदा एतेषां शब्दानाम् उपयोगः भवति कुतः अस्माभिः तथा क्रियते वयं श्लोकं कुर्मः तत्र एवं कुर्मः परन्तु कुत्रापि शास्त्रेषु एकस्य चकारस्यापि निरर्थकत्वेन उपयोगः न क्रियते कुत्रापि न क्रियते अथातो ब्रह्म जाप ओके हरे नमः इदानीं अथातो ब्रह्म जिज्ञासा इत्यत्र ओन्ली 8 लेटर्स वर्तते ज्ञातं वा 8 लेटर्स कृते व्याख्यानं कियदस्ति दीनदयाद्रिदासी वदतु 8 लेटर्स कृते अथातो ब्रह्म जिज्ञासा इत्यस्य व्याख्यानं कति पुटेषु सन्ति how many pages for व्याख्यान for this 8 letters कुमुदाक्षः वदतु 10 pages
न श्रूयते कुमुदाक्षः न श्रूयते म्यूट् कृतं Many pages, a lot. ಎಷ್ಟು A how many lot. pages? How many? A lot of pages. 100? A lot, he says, a lot of pages. A lot of how many pages? Бхуни Haridasaha. Пришпани. No, only, no, I will tell the answer. Only 8,000 pages. Only. Only. 8,000 Этот кутра. pages. Кутра этот ачарья. एवं सर्वत्रापि वर्तते इदानीं पश्यतु इदानीं दर्शयामि अत्र पश्यतु एतत् पुस्तकम् अस्ति वा किं नाम न्यायसुधी श्रीमन् न्यायसुधी न्यायसुधा ओके सुधा अत्र किम् उच्यते अत्र ब्रह्मसूत्राणाम् अर्थः लिख्यते ओके ब्रह्मसूत्राणाम् अर्थः प्रथमसूत्रं किम् अथातो ब्रह्म जिज्ञासा so this sutra is called अधिकरण ओके जिज्ञासा अधिकरणम् प्रथमसूत्रस्य अधिकरणस्य नाम किं जिज्ञासा अधिकरणम् इति उच्यते हियर यू सी अयं टीकाचार्यः कः टीकाचार्यः जयतीर्थमुनिः जयतीर्थ he know that he has written Vyakhyana for Madhvacharya's Bhashya okay तर्हि एकस्य सूत्रस्य अयं ग्रन्थः व्याख्यानं वा इदानीं पश्यतु अत्र जिज्ञासाधिकरणम् दृष्टं वा आम् दृश्यते जिज्ञासाधिकरणम् अथातो ब्रह्म जिज्ञासा इत्यस्य अर्थः एतत् पश्यतु आम् अत्र सर्वत्रापि जिज्ञासाधिकरणम् एकमेव सूत्रम् अयं ग्रन्थे एकस्य सूत्रस्य एव व्याख्यानं किं वा आश्चर्यं नाम अत्र पश्यतु एण्डिङ्ग् दिस् पश्यतु इति जिज्ञासाधिकरणव्याख्या सम्पूर्णा ज्ञातं वा पद्मावती दृष्टं वा दासी पठितुं शक्नोति वा दृष्टं ज्ञातं न श्रीकृष्णार्पणमस्तु इति लिखितम् अत्र वर्तते इति जिज्ञासाधिकरणा समाप्ता इति वर्तते ओके एकस्य सूत्रस्य अत्र व्याख्यानम् अद्भुतं नैव एतत् पुनः माध्वमते मध्वाचार्याणाम् अनुयायिनां मते एतत् एवं शंकराचार्याणां रामानुजाचार्याणां वल्लभाचार्याणां भास्कराचार्याणां सर्वैरपि एतावदेव एकस्य सूत्रस्य लिखितम् अत्र इदानीं मोर् देन् 1000 पेजस् वर्तते अत्र पश्यतु
पेजस् कति 1009 1010 न दृश्यते संख्या न संख्या न दृश्यते न दृश्यते संख्या अत्र वर्तते इदानीं दृश्यते किञ्चित् उपरि नव अधिक एकसहस्र 1000 10 एवं वर्तते एवं मध्वाचार्यस्य कृते इदानीम् 1000 पेजस् ओके शंकराचार्याणां कृते 1000 एवं 22 persons has written like this then how many pages has happened 22,000 yes for for one इदानीं पद्मावती वदति एवं चेत् भवतां संस्कृतस्य नमस्कारः नमस्कारः मास्तु संस्कृतम् एतावत् वर्तते मास्तु नमस्कारः गच्छामि इति वदति एतावत् वर्तते बहु वर्तते तदेव दृष्टं किल भागवतस्य एकस्य स्कन्दस्य कृते एतादृशं पुस्तकं लिखितम् परन्तु एतद् वेदान्तसूत्रस्य व्याकरणसूत्रस्य तथा नास्ति वेदान्तसूत्रस्य तथा वर्तते अतः किं भवति अथातो ब्रह्मजिज्ञासा इति सूत्रस्य यद्यपि अर्थः कः अथ अधिकारप्राप्त्यनन्तरम् अतः मोक्षरूपप्रयोजनसद्भावात् ब्रह्मजिज्ञासा कर्तव्या ब्रह्मणः जिज्ञासा नाम ज्ञातुम् इच्छा जिज्ञासा तावदेव ब्रह्मविषयक विचारः कर्तव्यः इति सूत्रार्थः रजरेणुदासः ज्ञातं वा मोक्षरूपप्रयोजनं भवति अतः ब्रह्मविषयक विचारः सर्वैरपि करणीयः कर्तव्यः इति सामान्यतः सूत्रस्य अर्थः परन्तु 20,000 पेजेस् लिखितम् अस्ति किन्तु आचार्य व्याकरणे तथापि महाभाष्यं लिखितं काशिकलिखितं विस्तृताः ग्रन्थाः एव एवं परन्तु एतावत् नास्ति सूत्रस्य एतावत् न भवति तत्र एकस्य सूत्रस्य 10 पुटानि अथवा 20 पुटानि भविष्यन्ति तावदेव that is enough in व्याकरणसूत्र परन्तु वेदान्तसूत्राणां वेदव्यासैः निर्मितम् अस्ति अस्य सूत्रस्य व्याख्यानं बहु वर्तते ओके अतः दीर्घकालिकपठनं भवति वेदान्तानाम् अत एव उक्तं पश्यन्तु अत्र पुस्तकानि कथं सन्ति दृष्टं वा आम् सर्वत्रापि पुस्तकान्येव पश्यन्तु कति सन्ति पुस्तकानि बहूनि पुस्तकानि एतत् सर्वं ब्रह्मसूत्राणां कृते अद्भुतम् ज्ञातं वा पश्यतु एतत् सर्वं भगवद्गीता कृते शीलप्रभुपादः अत्र वर्तते Tompkins Square Park
picture is from America, from New York, from Tompkins yes, Square yes, Park. yes, पश्यतु अत्र सर्वत्र पुस्तकानि А, पूर्वं पुस्तकानि एवं लिखितानि о, Раритет-то у него. दिस् इस् काल्ड् मैनुस्क्रिप्ट् अत्र किं वर्तते सर्वाणि पत्राणि सन्ति а, Was it on? भूर्जपत्रम् अत्र किं Wow. वर्तते पश्यतु पठतु Yes. Самхита, Веда Самхита, ऋग्वेद संहिता Веда Самхита. Wow. yes, this is Rigveda, okay? Нифига себе, в руку. Адбхутам дриштьям. Адбхутам кила. एतत् पुस्तकं किं भागवतपुस्तकं केवलं प्रथमस्कन्दस्य О, विज्ञानस्वामिभिः दत्तम् एतत् डौन्लोड् कृत्वा अत्र पश्यतु भागवतपुस्तकं о, о. Там ниже где-то читание Чаритамрита наша. Исконная стоит. ज्ञातं वा Ам, एतानि बहूनि अस्माकं सम्माननपत्राणि о. Это грамоты всякие. yes. अस्माकं गुरवः समीचीनं वा Ам, Тархи ким караниям. Прадхамам вьякаранам эва, ачарья. окей Прадхамам вьякаранам адьетавьям. Таданантарам этот сарвам. एतत् सर्वं कर्तुं शक्यते Таданантарам веданта сутрам. Корс. Бхавати. अतः संस्कृते अस्माकं एवं वाक्यं वर्तते एकस्मिन् जन्मनि एकं शास्त्रम् if a person is ready to read up to 80 years from his 8 years to 80 years up to 80 years then he can learn only one shastra एकस्मिन् जन्मनि एकं शास्त्रम् तावद् वर्तते बहु वर्तते Тархи асмабхи ким картавьям, ачарья. नैव यत्नः करणीयः प्रयत्नः करणीयः बहु भवति इदानीम् अहं मत्कृते न अहं वदामि एतानि सर्वाण्यपि पुस्तकानि मया अधीतानि सर्वाण्यपि पुस्तकानि मया अधीतानि I started at the age of 10. I started at the age of Miss Tamala. Yes, I started from that only. एतावत् पर्यन्तम् अध्ययनं कुर्वन्नेव अस्मि इदानीमपि इदानीं न समाप्तं बहु वर्तते तर्कशास्त्रं व्याकरणशास्त्रं वेदान्तशास्त्रं मीमांसाशास्त्रं इदानीं मम कियत् ज्ञानम् अस्ति मीन्स्
सर्वम् इदानीं ज्ञातुं मम शक्यते। यद्यत् पठ्यते तत् सर्वं ज्ञातुं शक्यते, समीचीनतया ज्ञातुं शक्यते, तावत् ज्ञानं भवति। 35 to 40 years teaching समाप्तम्। 40 years एतत् सर्वाणि अपि पुस्तकानि बहुवारं पाठितानि। ओके, कुमुदाक्षः पश्यति, सर्वं पश्यति कुमुदाक्षः, कदा अस्य पठनम् इति। भवति बिंदु बिंदु निपातेन क्रमशः पूर्यते घटः। यस, बिंदु बिंदु निपातेन क्रमशः पूर्यते घटः। If we do not put a drop of water into the pot, then how can it fills? बिंदु बिंदु निपातेन क्रमशः पूर्यते घटः। समीचीनम्। ओके, तदेव उच्यते। अतः हरये नमः। आचार्य, एकः प्रश्नः, short question. Why कथं वयं no in English why we write Brahma but pronounce Brahma? But here you see in कथने पुनः कथने तथैव कथनीयम् इति नियमः अस्ति। उच्चारणकाले ब्रह्मा, केचन वदन्ति ब्रह्मा, परन्तु ब्रह्म इति कथने दोषः नास्ति। ज्ञातं वा? उच्चारणकाले तथा भवति इति उच्यते, अङ्गीकृतम्, तदङ्गीकृतम् अस्ति शास्त्रेषु। उच्चारणं कथम् इति वर्तते, तत्र पुनः ब्रह्म इत्यपि उच्चारणं भवति, ब्रह्म इत्यपि उच्चारणं भवति। इदानीं पुनः कृष्णस्य पत्न्याः नाम किं? रुक्मिणी। ओके, कृष्णस्य पत्नी का? रुक्मिणी। परन्तु व्याकरणे, वैदिक व्याकरणे उच्यते रुग्मिणी। रुक्मिणी न रुग्मिणी, तथा वक्तुं शक्यते। तदा ब्रह्म ब्रह्म तद् उभयमपि भवति। Is any sutras about it? नैव, किमपि सूत्रं नास्ति। लौकिका। लौकिका इति न, संप्रदायः। संप्रदायः, संप्रदाये एवम् उच्चारणं वर्तते। संप्रदायः अपि प्रमाणं भवति अस्माकं। संप्रदाये वेदस्य उच्चारणकाले संप्रदायः भवति। बहुकालादारभ्य एवमेव उच्यते। इदानीं यद्यपि पश्यतु, वयं दक्षिणभारते वयं स्मः इदानीम्। ओके, उत्तरभारते केचन जनाः सन्ति, तत्र उच्चारणम् अन्यथा भवति। अहं पठामि इदानीं वामनपण्डितः। ओके, वामनः भगवान् वामनावतारः। ओके, परन्तु ते वदन्ति वामन पंडित। बंगाले बिहार बंगाले तत्र वामन पंडित इति वदन्ति। अतः किं कृतं? वभयोः अभेदः, वकारस्य बकारस्य अभेदः इति उक्तम्। एवं डलयोः अभेदः, जड जल डलयोः अभेदः। अतः प्रह्लाद अपि एवम् उच्यते। अतः डलयोः अभेदः। इदानीं नारायणवर्म इति वर्तते भागवते, ज्ञातं किल? जलेषु मां रक्षत मत्स्यमूर्तिः इति वर्तते। तत्र जलेषु मां रक्षत मत्स्यमूर्तिः, यादो गणेभ्यो वर्णस्य पाशात्
स्थले च माया वटवामनो व्यात् त्रिविक्रमख्ये वट विश्वरूपः दुर्गेष्वटव्यादिमुखादिश प्रभुः पायान् नृसिंहो असुरयूतपारिः इति स्तोत्रं नारायणवर्म स्तोत्रं भागवते षष्ठस्कन्धे सप्तमाध्याये ज्ञातं वा? तत्र व्याख्यानकाले किं कुर्वन्ति? व्याख्यानमध्ये जलेषु मां रक्षतु मत्स्यमूर्तिः इति वर्तते। अस्य अर्थः कः? यदा अहं जले भवामि तदानीं मम भीतिः न भवेत्, भयं न भवेत्। तदानीम् अहं मत्स्यमूर्तिम् अहं स्मरामि। अतः मत्स्यमूर्तिः मां यदा अहं जले भवामि तदा रक्षणं करोतु इति अर्थः। जलेषु मां रक्षतु मत्स्यमूर्तिः। परन्तु व्याख्याने किं क्रियते? जडेषु, जलेषु, जडेषु इति लकारं स्वीकृत्यापि व्याख्यानं कुर्वन्ति, डकारं स्वीकृत्यापि व्याख्यानं कुर्वन्ति। एवं परम्परायां किम् आगतं? लकारस्य डकारस्य अभेदः इति आगतम्। अतः उभयमपि स्वीकृत्य व्याख्यानं क्रियते। बहु स्वारस्यं वर्तते। अय्यो भवद्भिः बहु पठनीयम् अस्ति, अनन्तरं ज्ञायते किम् अस्ति इति। सर्वत्रापि न मया उक्तं किल, तत् मनसि भवति सर्वदा। किमिति? एकमपि अक्षरम्, एकमपि स्तोत्रं व्यर्थं नास्ति। सर्वमपि अतीव सुन्दरं संस्कृते, बहुवर्थगर्भितं, बहवः अर्थाः सन्ति। There are many meanings of every shloka, but we can't find it. What is the inner meaning? We do not know about thoroughly now also. अतः बहु वर्तते। नारायणवर्म इति ज्ञातं वा? व्रजरेणुदासः जानाति वा? भगवान् नारायण कवच। यस्। इदानीं तत्र किं क्रियते? भगवतः बहूनि रूपाणि सन्ति। मत्स्य, कूर्म, वराह, नृसिंह, वामन इत्यादि रूपाणि स्वीकृत्य जलेषु मां रक्षतु मत्स्यमूर्तिः। मत्स्यमूर्तिः जले यदा अहं भवामि तदानीं जलशकाशात् मम भयं न भवेत् इति दृष्ट्या रक्षतु इति प्रार्थनां करोति। ओके। स्थले च माया वटु वामनो व्यात्। स्थले यदा अहं भूमौ भवामि, पृथ्वी मध्ये यदा अहं संचरामि मां रक्षतु इति वर्तते। ज्ञातं वा पद्मावती? अत्र सन्देहः कः, प्रश्नः कः? यदा अहं जले भवामि तदानीं मत्स्यः मां रक्षतु इत्येव प्रार्थना कुतः? ओ नारायण, please protect me. If I call Narayana or if I call Keshava, Madhava, Govinda, Krishna, Hari, is Krishna is not protect me? Is he is not ready to protect me? If I call Jale, idanim aham Jale bhavami. Jale sancharam karomi. Tadanim Keshava mam rakshatu. Harihi Hare mam rakshatu. If I call like this, whether he protects me or not, why should we tell Jaleshu mam rakshatu matsyamurtihi? Okay, but here there are so many meanings. There are so many inner ideas in there. Is there? That's why they put the particular name Matsya only. Jala and Matsya both are interrelated, because this Narayana Kavacha, this Narayana Varma is the main stotra, because
a Dadichi, a rishi called Dadichi, every day he was chanting this Narayana Kavacha. Then his bones become very, very, very strong. So when this Indra wants to kill Vritrasura, he took a new ayuda, that is new weapon, that is called Vajrayuda. This Vajrayuda is made by Dadichi's bones. It is not made by Vajra, not by diamond. It is the weapon is made by the bones of Dadichi Maharshi. Because every day he was chanting this Narayana Kavacha every day, so many times in the day. So his bones become that much strong and no one can break it. So Indra made this weapon Vajrayuda by this bones only. Ataha Narayana Kavachasya Patanena Kimbhavati Padmavati Patanena Arogyam Samyak Bhavati Dehe Shakti Vardhate. Ataha Deha Shastram Adhikritya Asmakam Arogyam Adhikritya Atra connection Vartate. Jaleshu Mam Rakshatu Matsya Murti. Jala and Matsya. These two words are having so many meanings. It gives a full of health to us. The inner meaning is so many inner meanings there. Ataha jalamadye matsyaha eva bhavatu iti uchyate. Tadanantaram ekasmin dine vadami. Tatra bahu arogya shastram vartate tatra. Hare Namaha. Sri Krishna Arpanamastu. Hare Namaha. Hare Namaha. Namaha, Bahuni Dhanyavada. Bahudanyavad. Dhanyawada. Namaha. Evening, Bhagavad Gita Bhavishyati. Ох, интернет. Bahu adhyayanam